नजरसँ देख लहक कते कते दूर पर एक रंग साइज मे रहै छै तऽ नीक। ओहिठाम चलि जा ने, बैस जा, पकड़बै जा। अभी अहाँके एडिटिंग एतौ अहाँ छठि ठीक काज बुझाइ छै पूरा। देखियौ राति के ना अखन दिया भी राति के लाइट जरतै ना तब पता एकदम स्पष्ट, देखियौ तऽ स्पष्ट बुझाइ छै। इएह ठीक छै, लगभग ठीक बुझाइ छै। कनि मनि पहिले से एक बेर में चल एक बजे आ गया 3 सेट मारमे भ जाए। प्रसिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य यत्कामः तत्केयं पुनन्तु मा देवजनाः पुनन्तु मनसा पुनन्तु विश्वाभूतानि जातवेदः पुनेहि मा। ओम अपवित्रः पवित्रो वा सर्वावस्थां गतो विवाह जः स्मरेत पुण्डरीकाक्षं पुण्डरीकाक्षः गुणाथो हरिः ओम आनो भद्राः क्रतवोऽयं विश्वतो दधासो अपरीतासौद्विदः देवानो यथा सदमिद्विधे असन्न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरजूयताम् देवानाग्वं सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तां पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमत्रिधम्म अजमानं वरुणगं सोमवशिन सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेकजं तन्माता पृथिवी तत्पिताद्योः तद्ग्रावाणः सोमसुतो मयो भुवत दक्षिणा शृणुतं धिषया युवं मातमीशानं जगत सुखस्पतिं धियं जिह्वमवसेहुमहे वयम् ऊखानो यथा वेदसाम सद्विदे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नष्टारक्षो रक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति दधातु पृखदस्वाम पृथिव्यां पयोखधि कुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तु मजम्म विष्णोरराटमसि रराटमसि विष्णोः स्वप्नस्थो विष्णोः स्योरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। हरि ओम शान्तिः शान्तिः सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु अयमारम्भ शुभाय भवतु निर्विघ्नमस्तु। ओम श्रीमन् महागणाधिपति नमः। ओम लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम सची पुरंदराभ्यां नमः। ओम मातृचरण कमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ वासुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धि सहिता श्रीमन्महागणाधिपते नमः। एतद् कर्मधान देवता सांग सायुध सवाहन सपरिवारायै बाबा नरसिंहनाथाय नमः। ॐ सुमुखस्यैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नतस्य न जायते। शुक्लाम्बरधरं देवं सजीवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभिविचारसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरं तस्मै गणाधिपतये नमः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नातितेषां मङ्गलम् ये सान्निध्यस्थो भगवान् मङ्गलाय तनोहरे। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेन्द्रयुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। ये वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुर्भानु ब्रह्म विष्णु महेश्वरं सरस्वती प्रणम्यादो सर्वकार्यार्थसिद्धये। दीक्षिदन्त महाकाय कल्पान्तदानोपमां भैरवाय नमस्तुभ्यं मनोर्मामर्हसि। कलकलिकपाली कुण्डलो दण्डपाणि कल्पमनीयो क्रतु समय सपर्यात् विघ्न विच्छेद हेतु हरवन्यस्थोल्तनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं विघ्नेशं मधुगन्धपव्यालोलगन्धस्थलं दन्ताधात विदारितारि रुधिरे सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिं प्रदं कामदं। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं केरा पात अबै छै हारं गगनसदृशं मेघवर्णं शुभाङ्गं केरा पात आबि रहले योगभेद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। पंडित के बैठा दूर कर जा दूर को। हेलो बाबा थक दबै छी पूजा होइ छै। कनी दीप जला देंगे ना ऊपर में। परं किमपि तत्त्वमहं न जाने। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। गोविन्द जय जय गोपाल जय जय। गोविंद जय जय गोपाल जय जय राधा रमन हरि गोविंद जय जय गोविंद जय जय गोपाल जय जय राधा रमन हरि गोविंद जय जय गोविंद जय जय गोपाल जय जय राधा रमन हरि गोविंद जय बाबा नरसिंहनाथ की जय। देखो को प्रसाद के भोग लगाबा। प्रेरणा से जे ई प्रेरणा जागृत भेल है जे बहुत दिन भऽ गेल, विगत हमसब जे अष्टादश पुराण सब विष्णु महायज्ञ केने रही तकरा बहुत दिन भऽ गेल। पुनः एहि बात के राखी ताहिमे हमर समस्त ग्रामीण के विचार जहन बनतनि ओहि हिसाबसँ जे छै से अहूसँ विशाल यज्ञ करबाक हमरा सबके मन बनल अइ, जाहिमे हमर मनके भावना अइ जे हरिहरात्मक महायज्ञ करी, अष्टादश पुराणसँ हरिहरात्मक महायज्ञ जुड़ल रहत। अगिला बेरसँ एकटा यज्ञ बेसी हेतै, तऽ ताहि लऽ कऽ से आब हुनकर कृपा हेतनि, समाजके आशीर्वाद भेटतै तऽ बहुत बढ़िआँसँ भऽ जेतै। प्रेम से बोलिए सियावर रामचंद्र की जय।